अत्र उपस्थापयन्तु इति। नमस्सभायै नमामि जगदुत्पत्तिर्हेतवे वृषकेतवे क्लेशकर्मविपाकादिरहिताय हिताय च। केन्द्रीयसंस्कृतविश्वविद्यालयस्य श्रीरघुनाथकीर्तिपरिसरे धर्मसम्राट् स्वामी श्री करपात्रिजी महाराज वेदशास्त्रानुसन्धानकेन्द्रद्वारा समायोजितायाम् अस्यां व्याख्यानमालायां प्रवादौ विद्यालयस्य कुलगुरुवर्यान् प्रोफेसर् श्रीनिवास वर्खेडि महोदयान् मदीयान् प्रणामान् निवेदयामि। तथैव अस्माकं परिसरस्य पूज्यान् निदेशकमहोदयान् अपि अहं मदीयान् प्रणामान् निवेदयामि। एवम् अत्र समुपस्थितेभ्यः समेभ्यः मदीयाः प्रणामाः वर्तन्ते। पूर्वनिर्दिष्टं विषयम् अधिकृत्य किञ्चित् प्रतिपिपादयिष्यामि। विषयो वर्तते नित्यकर्मफलविचारः इति। सर्वत्र वाक्यार्थज्ञानं प्रति पदार्थज्ञानं कारणं भवति। अतः नित्यकर्मफलविचारः इत्यस्मिन् वाक्ये घटकानां पदानां विषये किञ्चित् आदौ वक्तुमिहे। अत्र नित्यकर्म इत्यत्र कर्मपदेन व्याकरणे अभिमतं कर्तुरीप्सिततमं कर्म इति विवक्षितं न भवति। तथैव न्यायशास्त्रे अभिमतं चलनात्मकं कर्म इत्यपि अभिमतं न भवति। अपि तु वेदविहितक्रिया, नित्यकर्म इत्यत्र कर्मपदेन वेदविहितक्रिया विवक्षिता भवति। तस्मात् वेदविहितक्रियात्वं कर्मत्वम् अस्मिन् वाक्ये। पुनः तस्मिन् कर्मणि किं नाम नित्यत्वम् इति जिज्ञासा भवति। तत्र उच्यते अनुष्ठाने फलविशेषाजनकत्वे सति अननुष्ठाने प्रत्यवायजनकत्वं नित्यत्वम्। अनुष्ठाने फलविशेषाजनकत्वे सति अननुष्ठाने प्रत्यवायजनकत्वं नित्यत्वं भवति। तादृशं नित्यकर्म यथा संध्यावन्दनादिकं प्रसिद्धमेव भवति इत्यादीनि संध्यावन्दनादीनि भवन्ति। तेषां नित्यकर्मणां किं फलं भवति इत्यत्र विचारः प्रस्तूयते। विचारो नाम न्यायादिप्रयोगरूपः इति प्रसिद्धः भवति। तत्र न्यायानां पञ्चावयववाक्यानां प्रयोगो भवति। स च विचारः विप्रतिपत्तिप्रयोजकः भवति। कुत्रचित् विप्रतिपत्ति भवति चेदेव विचारस्य अवसरः भवति, अन्यथा विचारस्य अवसरः न भवति। विप्रतिपत्ति भवति विरुद्धार्थप्रतिपादकं वाक्यद्वयं। यदा विरुद्धार्थप्रतिपादकं वाक्यद्वयं समुपस्थीयते तत्र संशयः भवति। उदाहरणार्थं कश्चन शब्दः नित्यः वदति, कश्चन शब्दः अनित्यः वदति। शब्दः नित्यः एकं वाक्यं भवति, अपरं विरुद्धं वाक्यं भवति शब्दः अनित्यः। एतादृशं वाक्यद्वयं यत्र भवति तत्र संशयः जायते। अतः विरुद्धार्थप्रतिपादकं यद् वाक्यद्वयं भवति सैव विप्रतिपत्तिः इति उच्यते। अतः अत्रापि भवति विप्रतिपत्ति। यतोहि नित्यकर्मणां संध्यावन्दनादीनां केचन अन्यदेव फलं स्वीकुर्वन्ति, केचन अन्यदेव फलं स्वीकुर्वन्ति, केचन अन्यदेव फलं स्वीकुर्वन्ति। उदाहरणार्थम् अत्र नैयायिकाः प्रत्यवाय अनुत्पत्ति नित्यकर्मणां फलम् इति वदन्ति। मीमांसकाः वदन्ति नित्यकर्मणां किमपि फलं न भवति, नित्यकर्म प्रत्यवायकर्मणां किमपि इति मीमांसकानां मतं भवति। नैयायिकानां मतं भवति नित्यकर्मणां फलम् अवश्यमेव स्वीकर्तव्यं भवति, तच्च फलं प्रत्यवायानुत्पत्तिः। तथैव वेदान्तनये उच्यते
उपात्त दुरितक्षयः नित्यकर्मणां फलं भवति। दुरितं नाम पापविशेषः। पूर्व बहुषु जन्मसु अस्माभिः यत् निषिद्धं कर्म आचर्यते, तेन निषिद्धकर्मणा अनन्तरं कदाचित् भाविजन्मनि दुःखं लप्स्यते। अतः तदेव उपात्त दुरितं भवति। अस्माभिः प्राप्तं यत् दुरितं भवति पापविशेषः, तस्य क्षयः भवति नित्यकर्मणा इति वेदान्तिनां मतं भवति। अतः अत्रापि वर्तते विप्रतिपत्तिः। केचन वदन्ति नित्यकर्मणां किमपि फलं नास्ति, केचन वदन्ति प्रत्यवायानुत्पत्तिरेव फलं, केचन वदन्ति उपात्त दूरितक्षयः इति। तस्मादत्र संशयः जायते, विचारस्य अवसरः प्राप्यते। तस्मादत्र नित्यकर्मणां फलं किम् इति विचारः कर्तुं शक्यते। तत्र मीमांसकानां पूर्वमतम् अभिप्रेत्य नैयायिकानां सिद्धान्तमतम् अथ च वेदान्तीनां मतं किमिति अत्र प्रस्तौमि। आदौ तु भाट्टानां मीमांसकानाम् इदमेव मतमस्ति, नित्यकर्मणां किमपि फलं नास्ति। यतोहि तत्र फलश्रवणं नास्ति। अहरः सन्ध्याम् उपासीत इत्यादि वाक्येन नित्यकर्मणां विधानं भवति, परन्तु किमर्थं एतादृशं कर्म कर्तव्यम् इति फलश्रवणं तत्र न भवति। यथा दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यादौ काम्यकर्मस्थले फलश्रवणं भवति, तथैव नित्यकर्मविधायकवाक्ये फलश्रवणं नास्ति। तस्मात् नित्यकर्मणां किमपि इष्टं फलं न भवति इति भाट्टानां मीमांसकानां मतं भवति। अत्र जिज्ञासा जायते, यदि नित्यकर्मणां किमपि फलं नास्ति तर्हि तत्र प्रवृत्तिः कथं जायते? यतोहि प्रवृत्तौ त्रीणि कारणानि भवन्ति। कुत्रचिदपि अस्माकं प्रवृत्तिः भवति चेत् तत्र अवश्यमेव त्रीणि कारणानि भवेयुः। तानि च एवं वर्तन्ते। प्रथमं तु भवति इष्टसाधनता ज्ञानं। यथा भोजनादौ अस्माकं प्रवृत्तिर्भवति, प्रवृत्तेः प्राग् एतादृशं ज्ञानं भवति भोजनं मदिष्टसाधनं। तत्र इष्टं फलं भवति बुभुक्षानिवृत्ति, बुभुक्षानिवृत्तिरूप इष्टस्य साधनं भवति भोजनम्। अतः इष्टसाधनता ज्ञानमन्तरा कुत्रचिदपि प्रवृत्तिर्न भवति। तथैव प्रवृत्तौ यथा इष्टसाधनता ज्ञानं कारणं भवति, तथैव कृतिसाध्यता ज्ञानमपि कारणं भवति। सत्त्वेपि इष्टसाधनता ज्ञाने कृतिसाध्यता भावे सति प्रवृत्तिर्न दृश्यते। उदाहरणार्थं चन्द्रानयनादौ अस्माकं चन्द्रानयनम् इष्टं भवति, तथापि अस्माकं चन्द्रानयने प्रवृत्तिर्न भवति। कश्चन चन्द्रम् अहम् आनेष्यामि इति कृत्वा प्रवृत्तो न भवति, यतोहि तत्र कृतिसाध्यता ज्ञानं नास्ति। कृतिसाध्यता ज्ञानम् इत्युक्ते अहं कर्तुं शक्नोमि एतादृशं ज्ञानं तत्र नास्ति। तस्मात् प्रवृत्ति। तथैव तृतीयं कारणं भवति बलवदनिष्ट अननुबन्धित्व ज्ञानं। बलवत् अनिष्ट अननुबन्धित्व ज्ञानं। बलवत् अनिष्टस्य यो हि अनुबन्धी भवति तत्र अस्माकं प्रवृत्तिर्न भवति। अनुबन्धी शब्दस्य अर्थः भवति सम्पादकः। उदाहरणार्थं कश्चन बुभुक्षुः वर्तते, तस्य बुभुक्षोः विषसम्पृक्तान्ने विषसम्पृक्तपायसादौ प्रवृत्तिर्न भवति। यतोहि तत्र विषसम्पृक्तं यत् अन्नं भवति, पायसम् इत्यादिकं किमपि अन्नं भवति, तत्र इष्टसाधनता ज्ञानम् अस्ति। इदम् अन्नं मदिष्टसाधनम् इष्टं भवति, तत्र बुभुक्षा निवृत्तिः। तस्याः बुभुक्षाः निवृत्तेः तत् साधनं भवति। इष्टसाधनता ज्ञानमपि भवति, कृतिसाध्यता ज्ञानमपि भवति। तत् उत्थाय भोक्तुमपि शक्यते, तथापि तत्र प्रवृत्तिर्न भवति। यतोहि तच्च अन्नं बलवद् अनिष्टस्य
बलवत् अनिष्टं भवति तत्र मरणात्मकं तस्य अनुबन्धी इत्युक्ते सम्पादकमेव भवति। तस्मात् तत्र बलवद् अनिष्ट अननुबन्धि ज्ञानाभावात् प्रवृत्तिर्न भवति। अतः प्रवृत्तौ त्रीणि कारणानि भवन्ति इति आदौ ज्ञातव्यम्। इष्टसाधनता ज्ञानं, कृतिसाध्यता ज्ञानं, बलवदनिष्टाननुबन्धित्व ज्ञानम्। अत्र अस्मिन् प्रसंगे इष्टसाधनता ज्ञानं विना कुत्रचिदपि प्रवृत्तिर्न भवति। इष्टं भवति फलम्। भाट्टानां मतानुसारेण नित्यकर्मणां किमपि फलं न भवति। यतोहि तेषाम् अयम् आशयः भवति, नित्यकर्म नाचर्यते चेत् प्रत्यवायः भवति, आचर्यते चेत् किमपि फलं न भवति। वेदेन विहितं कर्म वर्तते तस्मात् कर्तव्यम् इति तेषाम् आशयः भवति। तत्र आशंका जायते, यदि किमपि फलं नास्ति, यत्र फलं न भवति तत्र इष्टसाधनता ज्ञानमपि न भवति, यतोहि इष्टं किमपि नास्ति। नित्यकर्मणः किमपि इष्टं, यथा काम्यकर्मणः ज्योतिष्टोमादि यागादीनाम् इष्टं भवति स्वर्गं, तथैव भोजनस्य इष्टं भवति बुभुक्षा निवृत्तिः। तथैव नित्यकर्मणां किमपि इष्टं फलं नास्ति। अतः इष्टं फलं न भवति चेत् तत्र इष्टसाधनता ज्ञानमपि न भवति। अतः इष्टसाधनता ज्ञानाभावे सति तत्र प्रवृत्तिर्न स्यात् इति आशंका भवति। तत्र उच्यते, तत्र कश्चन पूर्वपक्षः भवति, तत्र अर्थवादादिकं किमपि इष्टं कल्पयिष्यामः इति उत्तरपक्षः कश्चन वक्तुम् अभिप्रेतः भवति, परन्तु एवं वक्तुं न शक्यते। आशंका एवमस्ति, यदि नित्यकर्मणां किमपि फलम् इष्टं नास्ति चेत् इष्टसाधनता ज्ञानाभावे सति तत्र प्रवृत्तिर्न स्यात्। तत्र किमपि अर्थवादवाक्ये यद् उक्तं फलमस्ति, कानिचन अर्थवादवाक्यानि भवन्ति। उदाहरणार्थं कश्चन श्लोकः वर्तते, संध्याम् उपासते ये तु सततं संसितः व्रताः विधूत पापास्ते यान्ति ब्रह्मलोक। अयम् अर्थवाद नाम प्राशस्त्य निंदा अन्यतरपरकं वाक्यम् अर्थवादः इति उच्यते। अत्र नित्यकर्मणां प्रशंसा एव वर्तते। इदं वाक्यं प्रशंसापरकं वाक्यं भवति, अर्थवादवाक्यम्। संध्याम् उपासते ये तु सततं संसितव्रताः, ये सततं संध्याम् उपासते तादृशाः संसितव्रताः निश्चितव्रताः ये जनाः भवन्ति, ते विधूतपापाः, पापं विधूतं कृत्वा इत्युक्ते पापाहननं कृत्वा पापस्य निवारणं कृत्वा ब्रह्मलोकं यान्ति इति वर्तते। एतादृशं यद् वाक्यं भवति, इदं स वाक्यम् अर्थवादपरकं वाक्यम् इति उच्यते। अतः अस्मिन् अर्थवादवाक्ये प्रतिपादितं यत् फलमस्ति ब्रह्मलोकवाप्ति, तदेव फलं नित्यकर्मणां स्वीक्रियतां। तथा च फलस्वीकृते सति तत्र इष्टसाधनता ज्ञानं भवति, तस्मात् इष्टसाधनता ज्ञानवशात् एव तत्र प्रवृत्तिर्भवति इति उच्यताम्। इति पूर्वपक्षे जाते सति तत्र पुनः भाट्टानाम् अयम् आशयः भवति, तत्र किमपि फलं स्वीकर्तुं न शक्यते। यदि नित्यकर्मणां किमपि फलं स्वीक्रियते तर्हि काम्य नित्यकर्मणोः कश्चन भेदः न भवति। यदि नित्यकर्मणां किमपि यदि फलं स्वीकुर्मः तदानीं नित्यकर्म अपि काम्यकर्म एव स्यात्। यतोहि यत्र फलकामनया कर्म क्रियते तच्च कर्म काम्यकर्म एव भवति, यथा दर्शपूर्णमासादिः। अतः यदि नित्यकर्मणाम् अर्थवादवाक्ये प्रतिपादितं यत् फलमस्ति तदेव फलं स्वीकृत्य तत्रापि इष्टसाधनता ज्ञानवशादेव प्रवृत्तिर्भवति इति उच्यते, तर्हि नित्यत्व काम्यत्वयोः अविरोधः स्यात्। यद् नित्यकर्म भवति तत्सर्वमपि कर्म काम्यकर्म अपि स्यात्, परन्तु तथा न भवति, सिद्धान्ते तथा न भवति।
पुनश्च यदि नित्यकर्मणां काम्यकर्मत्वमपि स्वीकुर्मः तर्हि फलकामनाभावे सति तत्र प्रवृत्तिर्न स्यात्। येषां फल काम्यकर्मणि किं भवति, येषां फलकामना न भवति तेषां काम्यकर्मणि प्रवृत्तिर्न भवति चेदपि प्रत्यवायो न भवति। काम्यकर्मसु सर्वत्र फलकामना अस्ति चेत् काम्यं कर्म विधीयताम्, फलकामना नास्ति चेत् काम्यं कर्म नाचर्यताम्। काम्यं कर्म फलकामना भावे सति यदि आचरणं न क्रियते, नाचर्यते काम्यं कर्म, तदानीं प्रत्यवायः न भवति। तथैव यदि नित्यफलं स्वीकुर्मः के प्रतिपा तदेव फलं नित्यकर्मणां स्वीकुर्मः। पुनश्च नित्यकर्मसु अपि काम्यत्वं स्वीकुर्मः, नित्यकर्मणामपि काम्यत्वमस्तु। यदि फलमस्ति चेत् तत् सर्वमपि कर्म काम्यमेव भवति। तर्हि फलकामना भावे सति येषां जनानां नित्यकर्मसु प्रवृत्तिर्न भवति तेषामपि प्रत्यवायो न स्यात्। परन्तु नित्यकर्मस्थले यैः नित्यकर्म नाचर्यते तेषां प्रत्यवायः अवश्यं भवति इति तु सर्वमतसिद्धान्तितं वर्तते। तस्मात् नित्यकर्मणाम् अर्थवादवाक्ये प्रतिपादितं यत् फलमस्ति तदेव फलं स्वीकृत्य इष्टसाधनता ज्ञानमपि सम्पाद्य प्रवृत्तिर्भवति नित्यकर्मसु इति वदामः इति वक्तुं न शक्यते। अतः भाट्टानाम् अयमेव आशयः भवति, नित्यकर्मणां किमपि फलं न भवति। तर्हि प्रवृत्तिर्कथं भवति? तत्र तेषाम् अयम् आशयः भवति, वेदबोधितकार्यता ज्ञानात्। वेदेन बोधितमस्ति, तत्र वेदबोधितकर्तव्यता वर्तते। वेदेन उक्तमस्ति इदं कर्म कर्तव्यं, तस्य फलमस्तु मास्तु इति विचारः न क्रियते। तत्र वेदेन विहितमस्ति तस्मात् कर्तव्यम्। इष्टसाधनता ज्ञानवशादेव प्रवृत्तिर्भवति इति तैः भाट्टैः मीमांसकैः नोच्यते। तस्मात् नित्यकर्मणां किमपि फलं नास्ति, अकरणे प्रत्यवायः। फलं नास्ति चेत् इष्टसाधनता ज्ञानं न भवति, इष्टसाधनता ज्ञानाभावे सति प्रवृत्तिर्न भवति इति यो हि प्रश्नः भवति तत्र तेषाम् इदम् उत्तरं भवति, इष्टसाधनता ज्ञानाभावेपि प्रवृत्तिर्भवति। कस्मात्? वेदबोधितकार्यता ज्ञानवशात्। वेदेन बोधितम् अस्ति चेत् अथवा वेदेन कर्तव्यं निश्चितं बोधितमस्ति चेत् तत्र प्रवृत्तिर्भवत्येव इष्टसाधनता ज्ञानस्य अभावेपि इति तेषाम् आशयः भवति। अतः तत्र विधूतपापा ते यान्ति ब्रह्मलोकम् अनामयम् इत्यत्र ब्रह्मलोकप्राप्तिरूपं यत् फलं नित्यकर्मणां प्रतिपादितं तच्च वस्तुतः फलं नास्ति, अपि तु प्रशंसापरकमेव वाक्यमस्ति इति भाट्टानाम् आशयः भवति। अत्र नैयायिकाः वदन्ति, इष्टसाधनता ज्ञानं विना तादृश कार्यता ज्ञान सहस्रेणापि प्रवृत्तेः असंभवात्। यतोहि नैयायिकानां सर्वमपि वाक्यं तर्कपरं भवति। अन्वय व्यतिरेकाभ्याम् एतत् सिद्धं भवति, इष्टसाधनता ज्ञानसत्त्वे प्रवृत्तिसत्त्वम्, इष्टसाधनता ज्ञानाभावे सति प्रवृत्त्यभावः। एतत्तु लोकसिद्धमस्ति। लोके सर्वत्र यत्र यत्र प्रवृत्तिर्भवति तत्र तत्र इष्टसाधनता ज्ञानं दृश्यते। अतः यत्र इष्टसाधनता ज्ञानं नास्ति इत्युक्ते यस्य कस्यचिदपि कर्मणः यदि किञ्चित् फलं नास्ति तत्र कार्यता ज्ञान सहस्रेणापि प्रवृत्तिर्न भवति। इदं कर्म कर्तव्यम्, इदं कर्म कर्तव्यं सहस्रवारम् उच्यते चेदपि यदि तस्य कर्मणः किमपि फलं नोच्यते, इष्टं फलं किमपि नोच्यते, तर्हि तत्र कस्यचिदपि प्रवृत्तिर्न भवात्। प्रवृत्तनता ज्ञानस्य क्षमेव सिद्धं वर्तते। यदि इष्टसाधनता ज्ञानस्य
प्रवृत्तिकारणत्वं सिद्धमस्ति तर्हि इष्टसाधनता ज्ञानं विना कुत्रचिदपि प्रवृत्तिर्न भवति। अतः नित्यकर्मणामपि किञ्चित् इष्टं फलम् अवश्यमेव स्वीकर्तव्यम् इति नैयायिकानाम् आशयः। अतः तच्च फलं भवति प्रत्यवायानुत्पत्तिः। प्रत्यवायस्य अनुत्पत्तिरेव नित्यकर्मणां फलं। किमपि फलं नास्ति इति न वदन्ति नैयायिकाः। फलमस्ति, तच्च फलं प्रत्यवायानुत्पत्तिः इति। अतः फलस्वीकृते यदि फलं स्वीक्रियते प्रत्यवायानुत्पत्तिरूपं फलम्, अथवा अर्थवादवाक्ये यत् प्रतिपादितं ब्रह्मलोकवाप्तिरूपं फलं तदपि फलं स्वीकुर्वन्ति। नैयायिकाः वदन्ति तच्च वाक्यं केवलम् अर्थवादपरं नास्ति, अपि तु फलमेव अस्ति। यतोहि अन्यत्र कुत्रचित् श्रूयते विश्वजिता यजेत इति। सर्वत्र दर्शनशास्त्रेषु विश्वजिन्यायः प्रसिद्धः वर्तते। विश्वजिता यजेत इदं यद्यपि काम्यं कर्म वर्तते, तत्र किमस्ति, कर्मणः विधानं तु कृतमस्ति, परन्तु फलश्रवणं नास्ति। विश्वजिता इष्टं भावयेत् इत्येवम् उच्यते। तच्च इष्टं किम् इति कुत्रचिदपि श्रुतं नास्ति। अतः विश्वजिता यजेत इत्यत्र मीमांसाशास्त्रे अथवा दर्शनशास्त्रे, विशेषतः मीमांसाशास्त्रे किञ्चित् कर्म विहितमस्ति, तस्य कर्मणः किमपि फलं नास्ति अथवा फलश्रवणं नास्ति चेत् तादृशानां सर्वेषामपि कर्मणां फलं स्वर्ग एव इति कल्प्यते। स्वर्गमेव फलं भवति इति उच्यते विश्वजिन्यायेन। यतोहि वेदेन विहितं यत् कर्म भवति तच्च कर्म निरर्थकं न भवति। पुनश्च कर्म विहितमस्ति, फलश्रवणं नास्ति, किञ्चित् फलम् अवश्यमेव कल्पनीयं भवति। तच्च फलं पशुपुत्रादिकं कल्पयितुं न शक्यते। यतोहि यः पुत्रवान् अस्ति तस्य कृते पुत्रस्य आवश्यकता नास्ति। यस्य पार्श्वे पशवः सन्ति तस्य कृते पशूनाम् आवश्यकता नास्ति। तस्मात् तादृशं फलं स्वीक्रियते यत् सर्वेषां कृते इष्टं भवेत्। तच्च फलं स्वर्गरूपमेव भवति। अतः यत्र फलश्रवणं नास्ति तत्र स्वर्गरूपफलं कल्प्यते। यथा विश्वजिता यजेत इत्यनेन वाक्येन विश्वजित् नामकः कश्चन यागः विहितः, तस्य यागस्य किमपि फलश्रवणं नास्ति, तत्र स्वर्गरूपं फलं कल्प्यते। तत्र स्वर्गरूपं फलं किमर्थं कल्प्यते? किमपि फलं तत्र फलकल्पना एव मास्तु इति शङ्कायां तत्र उच्यते। यदि तत्र फलकामना न, तत्र यदि फलकल्पना न क्रियते तर्हि कस्यचिदपि तस्मिन् कर्मणि प्रवृत्तिर्न स्यात्, इष्टसाधनता ज्ञानाभावात्। अतः स्वर्गरूपं फलं सर्वैः स्वीक्रियते, मीमांसकैरपि स्वीक्रियते। यदि स्वर्गरूपं फलं स्वीक्रियते तदेव इष्टं भवति। अतः इष्टसाधनता ज्ञानवशात् तस्मिन् कर्मणि कस्यचित् लोकस्य प्रवृत्तिर्भवति। तथैव अत्रापि नित्यकर्मस्थलेषु अपि किञ्चित् फलं स्वीकर्तव्यमेव। यदि फलं न स्वीक्रियते तर्हि तत्र इष्टसाधनता ज्ञानं न भवति। इष्टसाधते प्रवृत्तः नित्यमेव स्वीकर्तव्यम् इति तत्र एवम् उच्यते। संध्याम् उपासते ये तु सततं संसितव्रताः विधूतपापास्ते यान्ति ब्रह्मलोकम् अनामयम् इत्यस्मिन् श्लोके प्रतिपादितं ब्रह्मलोकवाप्तिरूपं फलं नित्यकर्मणां फलं भवतु, अथवा प्रत्यवायः अनुत्पत्तिः नित्यकर्मणां फलं भवतु, अथवा नित्यकर्माणि बहूनि भवन्ति, न केवलं सन्ध्यावन्दनमेव। दद्याद् अहरः श्राद्धं पितृभ्यः प्रीतिमावहन्। श्राद्धमपि नित्यकर्म भवति। श्राद्धकर्म नित्यमपि भवति। यथा दद्याद् अहरः श्राद्धं पितृभ्यः प्रीतिमावहन्, प्रीतिं प्रापयन् अहरः पितृभ्यः श्राद्धं दद्यात् इति वर्तते। अतः
अत्र नित्यं यत् श्राद्धकर्म वर्तते तस्यापि किञ्चित् फलं भवति। तच्च फलं पितृप्रीति। पितॄणां प्रीतिः, प्रीतिः नाम सुखं। पितॄणां सुखप्राप्तिरूपं फलं भवतु, तस्मात् अस्माभिः नित्यश्राद्धकर्म विधीयते। तथैव सन्ध्यावन्दनादीनि यानि नित्यकर्माणि वर्तन्ते तेषामपि किञ्चित् फलं भवति। प्रत्यवायानुत्पत्तिः भवतु अथवा ब्रह्मलोकवाप्तिः भवतु। पुनः नित्यं यत् श्राद्धकर्म वर्तते तस्य फलं भवति पितृप्रीतिः, इत्युक्ते पितॄणां सुखम्। पुनः अत्र आशंका जायते यत् नित्यं श्राद्धकर्म वर्तते तच्च कर्म यो हि येन कर्त्रा तत्कर्म विधीयते तस्मिन् कर्तरि फलं न भवति। सामान्यतया किं भवति, शास्त्रदर्शितं फलम् अनुष्ठानकर्तरि इति सामान्य नियमः वर्तते, उत्सर्गः वर्तते। शास्त्रेषु यत्किमपि फलं दर्शितं भवति तच्च फलं कः आप्नोति इति जिज्ञासायां सामान्यतया उच्यते शास्त्रदर्शितं फलम् अनुष्ठानकर्तरि। संध्यावन्दनं यो हि करोति, यः कर्ता भवति, तस्मिन्नेव कर्तरि तस्य कर्मणः फलम् आगमिष्यति। तथैव दर्शपूर्णमासयागः येन कर्त्रा विधीयते तस्मिन्नेव कर्तरि तस्य कर्मणः फलं स्वर्गरूपं फलम् आगच्छति। अर्थात् स्वर्गरूपं फलं स एव प्राप्नोति, अन्यः न प्राप्नोति। यतोहि अयं सामान्यः नियमो वर्तते यत् शास्त्रे दर्शितं यत् फलं भवति तच्च फलम् अनुष्ठानकर्तरि एव भवति। परन्तु अत्र जिज्ञासा जायते, एकं श्राद्धकर्म अपि नित्यं कर्म भवति। दद्याद् अहरः श्राद्धं पितृभ्यः प्रीतिमावहन् इति प्रतिपादितं वर्तते अनेन वाक्येन, नित्यश्राद्धं कर्म। पुनः अत्र तु अयं नियमः व्यभिचरति। इत्युक्ते श्राद्धकर्म यो हि आचरति कर्ता, तस्मिन् कर्तरि तस्य कर्मणः फलं न भवति, फलं तु पितरि भवति। पितॄणां प्रीत्यर्थं, पितॄणां सुखं स्यात्, तस्मात् श्राद्धकर्म विधि। अतः अन्नेन विधीयते फलम् अन्नेन प्राप्यते। तत्र उच्यते अयं यो हि नियमः वर्तते शास्त्रदर्शितं फलं कर्तरि अनुष्ठानकर्तरि, शास्त्रदर्शितं फलम् अनुष्ठानकर्तरि इति यो हि नियमः वर्तते स च नियमः उत्सर्गः वर्तते। यत्र कुत्रापि उत्सर्गः भवति तत्र कश्चन अपवादोऽपि भवति। इत्युक्ते अयं सामान्यनियमः वर्तते, अस्य न्यायस्य अस्य नियमस्य अन्यः कश्चन अपवादोऽपि भवितुमर्हति। स च अपवादः वर्तते सर्वत्र शास्त्रदर्शितं फलम् अनुष्ठानकर्तरि न भवति, कुत्रचित् अन्यत्रापि भवितुम् अर्हति। यथा अत्र श्राद्धकर्मणि अनुष्ठानकर्तरि फलं नास्ति, तत्र उद्देश्यता संबंधेन इति वक्तव्यं भवति। तत्र पितॄन् उद्दिश्य श्राद्धकर्म विधीयते, अतः उद्देश्यता संबंधेन तत्कर्म पितरि भवति, अतः उद्देश्यता संबंधेन यत्र कर्म भवति तत्रैव फलमपि भवति। कुत्रचित् पुत्रे जाते सति जातेष्टि कर्म क्रियते, तस्य कर्मणः फलं पुत्रः प्राप्नोति, तच्च कर्म पिता करोति। कर्म पिता आचरति, पुनः फलं च पुत्रः प्राप्नोति, जातेष्टि कर्मणः फलम्। अतः तत्रापि उद्देश्यता संबंधेन तत्कर्म पुत्रे एव भवति, अतः फलमपि पुत्र एव प्राप्नोति। तथैव श्राद्धकर्मणि उद्देश्यता संबंधेन कर्म पितरि एव भवति, अतः फलमपि पिता एव प्राप्नोति। अतः सर्वत्र शास्त्रदर्शितं फलम् अनुष्ठानकर्तरि एव भवति इति नास्ति। अयं तु सामान्य नियमः वर्तते। साधारणतया सामान्यतया शास्त्रदर्शितं फलम् अनुष्ठानकर्तरि भवति, कुत्रचित् अस्य अपवादोऽपि भवितुमर्हति। यथा
श्राद्धकर्मणि जातेष्ट्यादौ। पुनः अत्र प्राभाकराणां मीमांसकानाम् इदं मतं भवति यत् तत्र नित्यकर्मणां किञ्चित् फलं भवति, यतोहि फलं यदि न स्वीक्रियते तर्हि इष्टसाधनता ज्ञानं न भवति, इष्टसाधनता ज्ञानाभावे सति प्रवृत्तिरेव न भवति। तस्मात् नित्यकर्मणां फलं तैः पण्डापूर्वम् इति उच्यते। द्विविधम् अपूर्वं भवति, पण्डापूर्वं षण्डापूर्वम् इति। फलाजनकं, यतोहि मीमांसाशास्त्रे वेदविहितं यत्किमपि कर्म अस्माभिः आचर्यते तेन कर्मणा आत्मनि अपूर्वम् उत्पद्यते, तच्च अपूर्वं स्वर्गादिप्रापकं भवति। अतः यत्किमपि कर्म, विहितं कर्म वा निषिद्धं कर्म वा आचर्यते तेन कर्मणा अपूर्वम् उत्पद्यते, पुनः अपूर्वद्वारा सुखप्राप्ति स्वर्गप्राप्तिर्भवति इति तेषाम् आशयः भवति। तथैव नित्यकर्म आचर्यते चेत् नित्यकर्मभिः अपूर्वं जायते, तस्य अपूर्वस्य नाम भवति पण्डापूर्वम् इति। पण्डापूर्वम् इत्युक्ते फलाजनकम् अपूर्वम्। नित्य कर्म आचर्यते चेत अपूर्वं जायते, परन्तु तेन अपूर्वेण किमपि फलं न प्राप्यते। नित्यकर्मणां तु फलमस्ति अपूर्वं, पुनः नास्ति। अन्य काम्ये कर्मणि यागादि कर्म अस्माभिः आचर्यते। दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति वाक्येन विहितं यागकर्म अस्माभिः आचर्यते चेत् तेन कर्मणा अपूर्वं जायते, पुनः तेन अपूर्वेण फलं स्वर्गादि फलमपि जायते। अतः इदं षण्डापूर्वम् इति उच्यते। फलजनकम् अपूर्वं षण्डापूर्वं, फलाजनकं येन अपूर्वेण फलं न जायते तच्च अपूर्वं पण्डापूर्वम् इति प्राभाकरैः उच्यते। अतः नित्यकर्मणां फलमस्ति पण्डापूर्वं, तस्य अपूर्वस्य किमपि फलं नास्ति। यतोहि नित्यकर्मणां किमपि फलं न स्वीक्रियते चेत् तत्र प्रवृत्तिर्न भवति, अप्रवृत्त्याः पत्तिर्भवति। तस्मात् किञ्चित् फलं तैः कल्प्यते। तत्र उच्यते एतादृशं फलं स्वीकर्तुं न शक्यते, यतोहि यदि पण्डापूर्वरूपं फलं स्वीक्रियते चेदपि नित्येषु अपि काम्यत्वस्य हानिः आगच्छति, यथा पूर्वमुक्तं। पुनश्च तच्च अपूर्वं पुरुषार्थविशेषः नास्ति, यतोहि पुरुषार्थे एव यः स्वतः पुरुषार्थपदार्थः भवति तस्मिन्नेव कस्यचित् प्रवृत्तिर्भवति। पुरुषार्थपदेन सुखं सुखसाधनम् अथवा दुःखाभावः दुःखाभावसाधनम् इति स्वीक्रियते। सुखमपि स्वतः पुरुषार्थः वर्तते, सुखसाधनमपि स्वतः पुरुषार्थः इति उच्यते। तथैव दुःखाभावः दुःखाभावसाधनम्। सुखविषये सुखे वा अस्माकं प्रवृत्तिर्भवति, सुखसाधने अपि अस्माकं प्रवृत्तिर्भवति। दुःखाभावार्थम् अस्माकं दुःखं न स्यात्, दुःखाभावो स्यात्, तदर्थमपि प्रवृत्तिर्भवति। पुनः दुःखाभावस्य यत् साधनमस्ति तत्रापि प्रवृत्तिर्भवति सामान्यतया। परन्तु एतद् प्राभाकरैः यत् पण्डापूर्वम् अभ्युपेयते तत्र सुखत्वम् इत्युक्ते तच्च पूर्वं सुखमपि नास्ति, सुखसाधनमपि नास्ति, दुःखाभावरूपमपि नास्ति, दुःखाभावस्य साधनमपि नास्ति। तस्मात् तादृशं फलं स्वीक्रियते चेदपि तत्र प्रवृत्तिर् न भवति। केवलं फलमस्ति तस्मात् प्रवृत्तिर्भवति इत्यपि वक्तुं न शक्यते। यत् फलं स्वीक्रियते तच्च फलं स्वतः पुरुषार्थस्वरूपं भवेत्, तस्मादेव प्रवृत्तिर्भवति। अतः तादृशं नित्यकर्मणां फलं स्वीकर्तव्यं, यत् फले स्वीकृते सति प्रवृत्तिरपि स्यात्। तस्मात् प्राभाकरैः यत् पण्डापूर्वं नित्यकर्मणां फलम् इति स्वीक्रियते तदपि तथा समीचीनं नास्ति इति उच्यते। तर्हि अत्र नैयायिकैः यदुच्यते प्रत्यवाय अनुत्पत्तिः, प्रत्यवायस्य अनुत्पत्तिः। अनुत्पत्ति इत्यत्र
उत्पत्त्यभावः वर्तते स च अभावः प्राग्भावस्वरूपः इति वदन्ति। प्रत्यवायः भवति अनन्तरं प्राप्यमाणं यद् दुःखं भवति, भावि प्राप्यमाणं यद् दुःखं भवति तदेव दुःखं प्रत्यवाय पदेन व्यवह्रियते। तस्य अनुत्पत्तिः, प्रत्यवायस्य अनुत्पत्तिः नित्यकर्मणां फलम् इति नैयायिकः वदन्ति। तर्हि प्रत्यवाय अनुत्पत्तौ प्रत्यवायस्य अनुत्पत्तिः स्यात्। एतदर्थं नित्यकर्मसु कथं प्रवृत्तिर्भवति? यतोहि प्रत्यवायस्य अनुत्पत्तिः स्वतः पुरुषार्थ अस्ति न वा इत्यपि वक्तव्यं भवति। इत्युक्ते प्रत्यवाय स्यात् सुखाभाव रूपं स्यात् अथवा दुःखाभावस्य साधन रूपं स्यात्, तदैव तत्र प्रत्यवाय अनुत्पत्तौ प्रवृत्तिर्भवति। अतः तत्र कथं प्रवृत्तिर्भवति इत्यपि वक्तव्यं भवति। तच्च यथा एवमुच्यते, नित्यं कर्म आचर्यते चेत् प्रत्यवायस्य अनुत्पत्तिर्भवति। इत्युक्ते प्रत्यवायस्य अनुत्पत्ति इत्युक्ते प्रत्यवायस्य प्राग्भावः। नित्यं कर्म नाचर्यते, अस्माभिः नित्यं कर्म नाचर्यते चेत् प्रत्यवायस्य उत्पत्तिर्भवति। नित्यं कर्म विधीयते चेत् प्रत्यवायस्य अनुत्पत्तिः भवति। अनुत्पत्तिः भवति इत्युक्ते उत्पत्तिर् न भवति। तर्हि प्रत्यवायस्य अनुत्पत्ति अनादिकालात् वर्तते। प्रत्यवाय उत्पत्तेः प्राग्भावः, प्रत्यवाय अनुत्पत्ति इत्युक्ते प्रत्यवाय उत्पत्तेः प्राग्भावः स च अनादिकालतः वर्तते। यतोहि अनादिः शान्तः प्राग्भावः इति प्राग्भावस्य लक्षणमपि भवति। प्राग्भावः अनादि भवति। अतः प्रत्यवायस्य अनुत्पत्तिः अनादिकालतः वर्तते, तस्य संरक्षणं कर्तव्यं। प्रत्यवाय अनुत्पत्तेः संरक्षणं कथं भवति? नित्यकर्माचरणेन। यदा नित्यं कर्म आचर्यते तर्हि प्रत्यवाय अनुत्पत्तेः संरक्षणं भवति। यदि नित्यं कर्म नाचर्यते तर्हि प्रत्यवाय अनुत्पत्तेः अभावः इत्युक्ते प्रत्यवायः भवति। योगक्षेमार्थं प्रवृत्तिर्भवति इति उच्यते। योगक्षेमार्थं प्रवृत्तिर्भवति। योगः भवति अप्राप्तस्य प्राप्तिः, क्षेमः भवति प्राप्तस्य संरक्षणम्। योगार्थमपि इत्युक्ते अप्राप्तस्य वस्तुनः प्राप्त्यर्थमपि अस्माकं प्रवृत्तिर्भवति, पुनः प्राप्तस्य संरक्षणार्थमपि अस्माकं प्रवृत्तिर्भवति। अत्र नित्यकर्मणां यत् फलमस्ति प्रत्यवाय अनुत्पत्ति, प्रत्यवाय अनुत्पत्तिरूपं फलं प्राप्तमस्ति। इत्युक्ते अनादिकालतः प्रत्यवायस्य अनुत्पत्तिः वर्तते। नित्यम् इत्युक्ते प्रतिदिनं यथा यस्मिन् यस्मिन् काले नित्यं कर्म विहितमस्ति तस्मिन् तस्मिन् काले शास्त्रानुगुणं नित्यं कर्म आचर्यते चेत् तस्य प्रत्यवाय अनुत्पत्तिरूपस्य फलस्य संरक्षणं भवति। अन्यथा यदा नित्यकर्म परित्यज्यते तदैव प्रत्यवाय अनुत्पत्तेः हानिं। प्रत्यवाय अनुत्पत्तेः हानिः इत्युक्ते प्रत्यवायस्य उत्पत्तिर्भवति, दुःखस्य प्राप्तिर्भवति। तस्मात् प्रत्यवाय अनुत्पत्तिः रूपं यत् नित्यकर्मणां फलं भवति तस्य संरक्षणार्थम् अथवा प्रत्यवायस्य यो हि प्राग्भावः भवति तस्य प्राग्भावस्य संरक्षणार्थं नित्यं कर्म आचरणीयम् इति नैयायिकानां मतं भवति। अतः सामान्यतया मीमांसकाः इत्युक्ते भाट्टाः एवं वदन्ति, नित्यकर्मणां किमपि फलं नास्ति, नित्यकर्म नाचर्यते चेत् प्रत्यवायो भवति। तर्हि तत्र प्रवृत्तिर्कथं भवति इति प्रश्ने सति ते वदन्ति वेदबोधितकार्यता ज्ञानात्। वेदेन बोधितमस्ति तत्कर्म कर्तव्यम् इति कृत्वा तस्मात् कर्तव्यम्। इष्टसाधनता ज्ञानमस्तु मास्तु इति विचारः तत्र न क्रियते। नैयायिकाः वदन्ति लोके अन्वयव्यतिरेकः अस्ति, इष्टिर्न भवति। अतः सन्ध्यावन्दनादौ प्रवृत्त्यर्थं
इष्टसाधनता ज्ञानम् अवश्यम् आवश्यकं भवति। तस्मात् नित्यकर्मणां किमपि इष्टं फलं स्वीकर्तव्यमेव। तस्मात् प्रत्यवाय अनुत्पत्तिरूपम् अथवा अर्थवादवाक्ये प्रतिपादितं ब्रह्मलोकवाप्तिरूपं वा फलं नित्यकर्मणां फलमस्ति इति नैयायिकानाम् आशयः भवति। नैयायिकानां मते इष्टसाधनता ज्ञानवशात् प्रवृत्तिर्भवति। मीमांसकानां मतानुसारं वेदबोधित कार्यता ज्ञानमस्ति, तस्मात् प्रवृत्तिर्भवति इति उभयोः मतं वर्तते। उभयोः इत्युक्ते नैयायिकानां मीमांसकानां च मतं वर्तते। अत्र वेदान्तशास्त्रस्य इदं मतं भवति। ते एवं वदन्ति नित्यकर्मणां फलं तेपि अभ्युपगच्छन्ति। उपात्तदूरितक्षयः इति। उपात्तं यत् दूरितं, दूरितम् इत्युक्ते निषिद्धकर्मभ्यः जातं दूरितं पापविशेषः। दूरितं भवति पापविशेषः। स च पापविशेषः निषिद्धकर्मभ्यः एव जायते। अस्माकं बहूनि जन्मानि पूर्वं जातानि, तेषु तेषु बहुषु जन्मसु अस्माभिः निषिद्धं कर्म आचरितं। तेभ्यः कर्मभ्यः किञ्चित् दूरितं, दूरितम् इत्युक्ते पापविशेषः जायते। स च पापविशेषः दुःखं प्रति कारणं भवति। तस्य दूरितस्य क्षयः भवति नित्यकर्मणा इति अद्वैतवेदान्तस्य मतं भवति। कथं भवति इति किञ्चित् अत्र प्रस्तूयते। नित्यानाम् अकरणम्। नित्यानाम् अकरणम् इत्युक्ते नित्यानाम् अभावः, ततः प्रत्यवायः उपपत्तिः। इत्युक्ते नित्यकर्म यदि नाचर्यते, नित्यकर्म नाचर्यते चेत् दुःखं भवति। एवमुच्यते दुःखं तु निषिद्धकर्मणः कार्यं भवति। निषिद्धकर्म आचर्यते चेदेव दुःखं भवति, अन्यथा दुःखं न भवति। यतोहि दुःखस्य एकमेव कारणं निश्चितमस्ति, निषिद्धं कर्म। निषिद्धं कर्म एव दुःखकारणम्। अतः कुत्रचिदपि दुःखं लभ्यते चेत् तस्य दुःखस्य मूलभूतं कारणं भवति निषिद्धं कर्म। अतः बहुषु जन्मसु निषिद्धकर्मभ्यः जातं यत् दूरितमस्ति, तच्च दूरितं नित्यकर्मभिः नश्यते। यतोहि इदानीम् अस्माभिः यत् नित्यकर्म क्रियते, यावत् नित्यकर्म क्रियते, तच्च नित्यकर्म बहुभ्यः जन्मभ्यः विहितं प्राप्तं यत् दूरितं भवति, तस्य दूरितस्य क्षयाय भवति, नाशाय भवति। अत्र मीमांसकैः यदुच्यते अकरणे प्रत्यवायः इति वक्तुं न शक्यते इति एतेषाम् आशयः भवति। यतोहि नित्यानां यद् अकरणं भवति, नित्यकर्म नाचर्यते चेत् प्रत्यवायः भवति। प्रत्यवायं प्रति नित्याकरणं कारणम् इति मीमांसकाः वदन्ति। पूर्वं तु नित्यकर्मणां फलं किमस्ति, मीमांसकयोः तदर्हः आसीत्। इदानीं नित्यकर्म नाचर्यते चेत् किं फलं? नित्यकर्म क्रियते चेत् किमपि फलं नास्ति इति भट्टानां मतम् आसीत्। नित्यकर्म नाचर्यते चेत् प्रत्यवायस्य उत्पत्तिर्भवति। अतः प्रत्यवाय उत्पत्तौ नित्याकरणं, नित्यस्य अकरणं कारणम् इति भट्टानां मतम् आसीत्। तत्र वेदान्तिभिः एवमुच्यते नित्याकरणं प्रत्यवायस्य कारणं न भवति। प्रत्यवायस्य कारणं तु निषिद्धं कर्म एव भवति। यतोहि प्रत्यवायः भवति दुःखविशेषः। भावी प्राप्यमाणं यद् दुःखं भवति तदेव दुःखं प्रत्यवायपदेन विवर्ह्यते। सर्वस्यापि दुःखस्य कारणं केवलं निषिद्धं कर्म एव भवति, नित्यस्य अकरणम्। इदं तु निषिद्धं कर्म नास्ति, नित्यस्य अकरणम् अभावस्वरूपम् अस्ति। नित्यस्य अकरणम्, अकरणम् इत्युक्ते नित्यस्य करणाभावः।
अयं च अभावः अस्ति, कर्म नास्ति, तस्मात् नित्याकरणं, नित्यकर्मणाम् अकरणम्, अनाचरणं, नित्यकर्मणां यद् अनाचरणमस्ति तच्च प्रत्यवायस्य कारणं भवितुं नार्हति। तर्हि प्रत्यवायस्य कारणं किमस्ति? प्रत्यवायस्य कारणं भवति निषिद्धं कर्म। अस्माभिः यत् निषिद्धं कर्म आचर्यते तदेव कर्म प्रत्यवायस्य कारणं भवति। तर्हि नित्यकर्मणा साकम् अस्य प्रत्यवायस्य अथवा उपात्तदुरितस्य कः सम्बन्धः अस्ति? तत्र उच्यते नित्यकर्म आचर्यते चेत् उपात्तं यत् दुरितमस्ति तस्य क्षयः भवति, अनन्तरं निषिद्धकर्मणा प्राप्यमाणं यत् दुःखमासीत् प्रत्यवायस्वरूपं दुःखं तस्य प्राप्तिर्न भवति। अतः अत्र तैत्तिरीयोपनिषदि आदौ एव भगवता भाष्यकारेण अत्र अयं विचारः प्रस्तूयते। अकुर्वन् विहितं कर्म निन्दितं च समाचरन्, अकुर्वन् विहितं कर्म निन्दितं च समाचरन् प्रसक्तश्चेन्द्रियार्थेषु नरः पतनमृच्छति इति स्मृतिवचनं वर्तते। तत्र कश्चन विचारः तत्र प्रस्तूयते। अकुर्वन् इत्यत्र सत्रिप्रत्ययः वर्तते, पुनः समाचरन् इत्यत्रापि सत्रिप्रत्ययः वर्तते। अस्य सतुः इत्युक्ते सत्रिप्रत्ययस्य अर्थः कः, कस्मिन् अर्थे अत्र सत्रिप्रत्ययः विहितः इति तत्र विचारः कृतः वर्तते। सत्रिप्रत्ययः द्वयोः अर्थयोः भवितुम् अर्हति, लक्षणार्थे हेत्वर्थे च। लक्षणहेतोः क्रियायाः इति पाणिनिसूत्रं वर्तते। लक्षणार्थेपि सत्रिप्रत्ययः भवति, हेत्वर्थेपि सत्रिप्रत्ययः भवति। अत्र अकुर्वन् विहितं कर्म निन्दितं च समाचरन् इत्यत्र सत्रिप्रत्ययः लक्षणार्थे वर्तते, हेत्वर्थे नास्ति। अस्य सामान्य अर्थः भवति विहितं कर्म अकुर्वन्, पुनः निन्दितं च कर्म समाचरन्। यः विहितं कर्म न करोति अथ च निषिद्धं कर्म समाचरति तादृशः नरः पतनं रिच्छति, पतनं प्रति गच्छति, इत्युक्ते नरकं प्रति गच्छति इति अस्य श्लोकस्य आशयः वर्तते। पुनः अकुर्वन् विहितं कर्म, विहितं यत् नित्यं कर्म वर्तते तत् कर्म न क्रियते चेत् नरः पतनं रिच्छति, इत्युक्ते प्रत्यवायं प्राप्त। अतः प्रत्यक्षणं तत्र सिद्धान्ते उच्यते नित्याकरणं प्रत्यवायस्य लक्षणं भवति। लक्षणम् इत्युक्ते चिह्नं। कश्चन जनविशेषः वर्तते नित्यं कर्म नाचरति, तत्र एतल्लक्षणमस्ति अयं दुःखभाग् भविष्यति। इत्युक्ते यो हि जन नित्यं कर्म नाचरति तत्र एतल्लक्षणमस्ति दुःखभोक्तृत्वरूपम् इति अनुमीयते। यतोहि दुःखं तु प्राप्तव्यमेव अस्ति, यतोहि उपात्तदुरितमस्ति। पूर्वजन्मसु निषिद्धं कर्म आचरितं तेन अथवा तैः कर्मभिः यज्जातं दुरितमस्ति तेन दुरितेन पापविशेषेण दुःखं प्राप्तव्यमस्ति। यदि नित्यं कर्म आचर्यते चेत् दुःखस्य प्राप्तिर्न भविष्यति, दुःखं कर्म नाचर्यते चेत् दुःखस्य प्राप्तिर्भविष्यति। अतः अत्र अकुर्वन् इत्यत्र यो हि सत्रिप्रत्ययः वर्तते स च प्रत्ययः लक्षणार्थे अस्ति, हेत्वर्थे नास्ति। लक्षणार्थे इत्युक्ते चिह्नं। ये जनाः नित्यं कर्म नाचरन्ति तत्र एतत् चिह्नमस्ति, एतत् लक्षणमस्ति दुःखभोक्तृत्वरूपं, प्रत्यवाय प्राप्यत्वरूपम्। इत्युक्ते प्रत्यवायम् अवश्यं प्राप्स्यति, दुःखम् अवश्यं प्राप्स्यति, इदं लक्षणमस्ति। तत्र नित्याकरणं प्रत्यवायस्य कारणम् इति वक्तुं न शक्यते, यतोहि नित्याकरणं निषिद्धं कर्म नास्ति। दुःखस्य जनकं तु केवलं निषिद्धं कर्म एव भवति। नित्याकरणम् इदं तु निषिद्धं कर्म नास्ति, तस्मात् प्रत्यवायस्य नित्याकरणं कारणं कथमपि भवितुं नार्हति। अतः अकरणे प्रत्यवायः, नित्याकरणे प्रत्यवायः
नित्याकरणं प्रत्यवायस्य कारणं भाट्टैः यदुच्यते तत् समीचीनं नास्ति इति वेदान्तिभिः उच्यते। वेदान्तशास्त्रानुसारम् इदमेव निष्कर्षितं भवति यत् नित्यकर्मणा उपात्तदुरितक्षयः भवति। जन्मभ्यः बहुभ्यः जन्मभ्यः यद्यत् निषिद्धं कर्म आचरितं तेषां सर्वेषां कर्मणामपि फलं प्रत्यवायरूपं भवति, दुःखं भवति। अतः तादृशफलजनकं यद् दुरितं भवति तस्य दुरितस्य नाशः नित्यकर्मणा भवति। तस्मात् नित्यं कर्म आचरणीयम् इति अद्वैतवेदान्ते उच्यते। अतः आहत्य एवं वक्तुं शक्यते यत् मीमांसाशास्त्रानुसारं नित्यकर्मणां किमपि फलं नास्ति, क्रियते चेत् किमपि फलं न प्राप्यते, अकरणे प्रत्यवाय भवति। तस्मात् अवश्यमेव नित्यं कर्म आचरणीयम्। न्यायशास्त्रानुसारं नित्यकर्मणां फलमस्ति प्रत्यवाय अनुत्पत्तिः। प्रत्यवायस्य अनुत्पत्तिः स्यात्, उत्पत्तिः न स्यात्। प्रत्यवाय अनुत्पत्तिरूपः फलं नित्यकर्मणाम् अस्ति। तस्मात् नित्यं कर्म अवश्यम् आचरणीयम् इति नैयायिकानां मतं भवति। वेदान्तशास्त्रानुसारम् उपात्तदूरितक्षयः जन्मभ्यः बहुभ्यः जन्मभ्यः यद्यत् निषिद्धं कर्म आचरितं तेषां कर्मणाम् अथवा तैः कर्मभिः दुरितम् इत्युक्ते पापविशेषः जायते आत्मनि, तस्य दुरितस्य क्षयः भवति नित्यकर्माचरणेन। तस्मात् नित्यं कर्म अवश्यम् आचरणीयम् इति वेदान्तशास्त्रस्य मतं भवति। एतावद्भिः उक्त्वा अद्य अस्यां व्याख्यानमालायां मह्यम् अवसरं दत्तवद्भ्यः वेदशास्त्रानुसन्धानकेन्द्रस्य समेभ्यः आयोजकेभ्यः विशेषतः संयोजकेभ्यः अंकुरवत्स महोदयेभ्यः विशेषरूपेण धन्यवादान् वितीर्य अत्रैव स्वामी यदि अत्र कृते व्याख्यान कश्चन संशयः कस्यचित् अस्ति चेत् प्रष्टुं शक्यते। कोटिशः धन्यवादाः महोदयाः। भवन्तः नित्यकर्मणां फलविचारः इति विषये बहु सम्यक्तया कथं नित्यकर्मणाम् अनुष्ठाने प्रत्यवायः भवति, कथं च अनुष्ठाने तेषां फलस्य लब्धिः इति विषयं स्वीकृत्य बहु सम्यक्तया बोधितवन्तः। तदपि न्यायदिशा, मीमांसादिशा, वेदान्तदिशा च त्रिषु अपि दर्शनेषु भवन्तः गत्वा सम्यक् विषयम् उपस्थापितवन्तः। भवतां मुहुर्मुहुः धन्यवादाः। इदानीं यदि प्रश्नाः केषाञ्चन सन्ति ते सन्देशमाध्यमेन प्रष्टुं शक्नुवन्ति। वस्तुतः भवद्भिः यया भाषया सरला भाषया यथा उक्तमस्ति सर्वेषां संशयाः छिन्नाः एव, तत्र नास्ति संशयः। अतः शान्तिमन्त्र